श्री वेंकटेश्वर प्रपत्ति ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोपराम् प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत् क्षान्तिसंवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगाम् पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् श्रीमन्कृपाजलनिदे कृतसर्वलोकसर्वज्ञशक्तनतवत्सल सर्वशेषीन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये आनूपुरार्पितसुजातसुगन्धिपुष्पसौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि सवानुभव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सद्यो विकासि समुदित्वरसान्द्ररागसौरभ्यनिर्भरसरोरुहसाम्यवार्ताम् सम्यक्क्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये रेखामयध्वजसुधाकलशातपत्रवज्राङ्कुशाम्बुरुह कल्पकशङ्कचक्रै ैरलङ्कृतातलौ परतत्त्वचिह्नौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये ताम्रोदरद्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूतमहेन्द्रनीलौ उध्यन्नखाङ्शुभिरुद्धस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सप्रेमभेति कमलाकरपल्लवाभ्याम् संवाहनेऽपि सपदिक्लममाधदानौ कान्ताववाग्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये लक्ष्मीमहीतदनुरूपनिजानुभावनीलादिव्यमहिषीकरपल्लवानाम् दि आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये नित्यान्नमद्विधिशिवादिकिरीटकोटिप्रत्युत्पदीप्तनवरत्नमहप्ररोहै नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये विष्णोर्पदे परमै त्युदितप्रशंसौ यौ मध्वौत्सयिति भोग्यतयाप्युपातौ भूयस्तथेति तव पाणितलप्रदिष्टौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये पार्थाय तत्सदृशसारिथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिततौ करदौक्षितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये मन्मोर्ध्निकाल्यफणे विकटाटवीषु वी श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्येऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये अम्लानहृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणाय मानौ आनन्दिताखिलमनोनयनौ तवैतौ चरणौ शरणं प्रपद्ये प्रायः प्रपन्नजनता प्रथमाऽवगाह्यौ मातःनाविवशिरोरमृताय मानौ प्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये सत्त्वोत्तरे सततसेव्यपदाम्बुजेन संसारतारकदयाभ्रदृगञ्चलेन सौम्योपयन्तृमुनिनाम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये श्रीश्रिया श्री घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवध्यगुणाय तुभ्यं स्यान् किङ्करो वृषगिरीश न जातु मह्यम् इति श्रीवेङ्कटेशप्रपत्तिः